शिवशक्त्या युक्तो यदि भवति सक्तप्रभवितं न चेदेवं देवो न खलु कुशलकः स्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहरविरिञ्जादिभिरपि प्रणन्तुं स्तोतुं वा कथमगतपुण्यप्रभवति तनीयां सुं तव चरणपङ्केरुखभवं विरिञ्जहि सञ्चिन्वन् विरचयति लोकानविकलं वकत्येनं सौरिः कथमविसहस्रेण शिरसाम् अरहा संक्षुत्तेनं भजति वसितोद्धूलनविधिम् अविद्याना अन्धस्तिमिरमिहरद्देवनगरी जडानां चैतन्यस्तवकमकरन्दस्मृतिधरी श्रुतिधरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदो निमग्नानां दंष्ट्रा मुररिपुवराकस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेघानैवासि प्रकटितवराभ्येत्यभिनया भयाद्रादुं दातुं बलमिच्छवाञ्चा समधिकं शरण्ये लोकानां तव हि शरणावेव निपुणो हरिसद्ध्वमाराध्या प्रणतजनसौभाग्यजननीं पुराणारी भूत्वा पुररिपुमपेक्षोभमनयते स्मरो वित्वां नत्वा रतिलयेन लेख्येन वपुषा मुनीनाभ्यन्तः प्रभवति मोहाय महदां धनुः पुष्पं मौर्वीं मधुकरमयी पञ्चविशिका वसन्तसामन्दो मलयमरुदायो धनरतका तथाप्यका सर्वं मे गिरिसुते कामभिकृपाम् अभागां ते लब्धा जगति रमणङ्गो विजयते क्वणत्काञ्चीधामा करिकलपकुम्भस्तननदा परीक्षीणा मध्ये परिणतचरच्चन्द्रवदना धनुर्बाणान् वासं शृणि अपि ददाना करदलैः पुरस्तां दास्तां नः परमतिदुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविडविवाडी परिवृते मणिद्वीपे नीपो पवनुदि चिन्तामणिगृहे शिवाकारे मञ्जे परमशिवपर्यङ्गनिलयां भजन्ति त्वां धन्या कतिचन सितानन्दलहरीं महीं मूलाधारे काम्भ्यमणिमूरे उतभगं स्थितं स्वाधिष्ठाने हृदि मरुदाकाशमुपरि मनो अभिभ्रूमध्ये सकलमभिभित्वा कुलपदं सहस्रारे पद्मे सहरहसि पत्या विकरसे सुधाधारासारै चरणयुगलान्धर्विगलितैः प्रपञ्चं सिञ्जं ते पुनरभिरसाम्नायमकसः अवाप्य स्वां भूमिं भुजगनिभमुत्तिष्ठवलयं समात्मानं कृत्वा सुभिषे कुलकुण्डे कुकर्णे।